ओम गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायैत् सर्वविघ्नोपशान्तये केशवनारायण माधव गोविन्दविष्णो मधुसूदना त्रिविक्रमवामन श्रीधरा ऋषिकेशपद्मनाभदा वासुदेव सङ्कर्षणवासुदेवप्रज्युम्ना अनिरुद्धपुरुषोत्तम अधोक्षजा नारसिंहा अच्युतजनार्दना उपेन्द्रश्रीहरिश्रीकृष्णा ॐ भूर्भुवसुवः ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान्मृत्योर्मुक्षीयमामृतात् ओ मा पोहिष्ठा मयोभुवस्तानवूर्जे दधातना महेरणाय चक्षसे यो वः भाजयते हनः उशतीरिवमातरः तस्मा अरङ्गमामवो यस्य क्षया यजिन्वधा आपो जनयधा च नः सूर्यश्च मामन्युश्च मन्युपतयश्च कृतेभ्यः पापेभ्यो रक्षन्ताम् यद्रात्रिया पापमकार्षम् मनसा वाचा हस्ताभ्याम् पद्भ्यामुदरेण शिष्णा रात्रिस्तदवलुम्पतो यत्किञ्च दुरितं मयि इदमहं माममृतयोनौ सूर्य ज्योतिषी जुहोमी स्वाहा आप पुनन्तु पृथिवी पृथिवी पूता पुना पुन ब्रह्मणस्पतिब्रोता पुना तुमां। यदुच्छिष्टमभोज्यम् यद्वा दुश्चरितं ममा सर्वम् पुनन्तु मापो सताम् च प्रतिग्रहगस्वाहा ओ अग्निश्च मामन्युश्च मन्युपतयश्च मन्यो कृतेभ्यः पापेभ्यो रक्षन्ताम् यदह्ना कुरुते ते पापम् मनसा वाचा हस्ताभ्यां पद्भ्यामुदरेण शिष्णा अहस्तदवलुम्पतु यत्किञ्च दुरितं मयि इदमहं माममृतयोनौ सत्ये ज्योतिषि जुहोमि स्वाहा ॐ नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः ॐ कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ सहनावतु सहनौ भुनक्तु सहवीर्यङ्करवावहै तेजस्विनावधीतमस्तु माविद्विषावहै ॐ शान्तिश्शान्तिश्शान्तिः शान्ति सर्वे जनाः सुखिनो भवन्तु समस्तसन्मङ्गलानि सन्तु सर्वं श्रीकृष्णपरब्रह्मार्पणमस्तु ॐ शान्तिः शान्तिः शान्तिः